नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः भ्वादिप्रकरणपाठे सर्वेषां स्वागतमस्ति। अद्य 64-अधिक-100तमः पाठः प्रारभ्यते। विगते पाठे टुभ्राज्री टुभ्राश्री टुभ्लाश्री दीप्तौ इति त्रयाणां धातूनां रूपाणि प्रायः साकल्येन निगदितानि। ततः अग्रे अद्य स्यमु स्वन ध्वन शब्दे इत्यारभ्य यथाशक्यं केषाञ्चित् धातूनां रूपाणि निगद्यन्ते। जानन्ति भवन्तः फणादिगणः प्रचलति। फणादिगणपठितानां सप्तानां धातूनां फणां च सप्तानाम् इति सूत्रेण विकल्पेन लिटि लकारे एत्वाभ्यासलोपो भवतः। स्यमु धातुः अपि फणादिः अस्ति, स्वन धातुः अपि फणादिः अस्ति। अग्रे यः ध्वन धातुः अस्ति स फणादिर्नास्ति। स्वन धातु पर्यन्तम् एव फणादयः सप्तधातवः संजायन्ते। अतः एत्वाभ्यासलोप विधानं स्वन धातु पर्यन्तम् एव भविष्यति, न तु ध्वन धातोः इति ध्येयम्। अग्रे स्यमादयः क्षरत्यन्ताः परस्मैपदिनः इति उल्लिखितं ग्रन्थे। स्यमु धातुम् आरभ्य अग्रे यः क्षर संचलने धातुः आयास्यति तं धातुपर्यन्तं यावन्तो धातवः सन्ति ते सर्वे परस्मैपदिनः सन्ति। इमे धातवः अनुदात्तेतः न सन्ति, स्वरितेतः न सन्ति, ङितो न सन्ति, ङितो न सन्ति। अतः एभ्यः धातुभ्यः आत्मनेपदं न भवति, उभयपदमपि न भवति, किन्तु परस्मैपदमेव भवति। आत्मनेपद निमित्तहीनात् धातोः शेषात् परस्मैपदं स्यात्। तेन स्यमु धातोः रूपाणि वक्तव्यानि। अयं धातुः उदित वर्तते, ह्रस्वः उकारः इत्संज्ञकः वर्तते। उदित्वस्य फलं पूर्वं पौनः पुण्येन उक्तमेव। उदितो वा इति सूत्रेण त्वायाम् इति विकल्पः। स्यम धातोः रूपाणि लटि लकारे लटिति शपि स्यमति इत्यादीनि। स्यमति स्यमतः स्यमन्ति, स्यमसि स्यमथः स्यमथः, स्यमामि स्यमावः स्यमामः। लिटि लकारे फणादित्वात् यद्यपि स्यम धातौ यः अकारः सः असंयुक्त हल मध्यस्थो नास्ति। यतो हि सकार यकारयोः संयोगः वर्तते। एत्वाभ्यासलोपौ कस्य भवतः? यह धातुः असंयुक्त हल मध्यस्थाकारवान् भवति। अत्र अकारस्तु अस्ति, ह्रस्वः अस्ति, परन्तु असंयुक्त हल मध्यस्थो नास्ति। एकतः हल वर्तते पर विभागे असंयुक्तः, परन्तु पूर्व विभागे यः हल वर्तते सः संयुक्तः सकार यकारयोः संयोगात्। अतः एक हल मध्ये इति सूत्रेण अप्राप्तस्य एत्वाभ्यासलोपस्य विधानम् अनेन सूत्रेण कृतं फणां च सप्तानां।
फणादिपाठात् असंयुक्त हल मध्यस्थत्वाभावेपि तथैव एत्वं भवति यथा राज्री भ्राज्री भ्राश्री भ्लाश्री एतेषु धातुषु अतः अभावेपि आकारस्य एत्वं भवति। तेन लिटि लकारे रूपाणि भविष्यन्ति। एत्वाभ्यास लोप पक्षे सस्याम स्येमतुः स्येमुः स्येमिथ स्येमथुः स्येम सस्याम सस्यम स्येमिव स्येमिम। एत्वाभ्यास लोपाभावे रूपाणि भवन्ति। सस्याम सस्यमतुः सस्यमुः सस्यमिथ सस्यमथुः सस्यम सस्याम सस्यम सस्यमिव सस्यमिम। अग्रिमेषु लकारेषु कश्चन विशेषो नास्ति, अतः एकैकं रूपम् उच्यते। लुटि स्यमिता लृटि स्यमिष्यति लोटि स्यमतु लङि अस्यमत् विधिलिंगि स्यमेत् आशीर्लिंगि स्यम्यात्। लुङि धातोः मान्तत्वात् हम्यन्तक्षणश्वश जागृणिष्वेदिताम् इति अकारस्य वृद्धेर् निषेधो भवति। अतः एकमेव रूपं भवति, वृद्धिर्विकल्पेन न भवति। अतः लुङि अस्यमीत् इति एकं रूपं, लृङि अस्यमिष्यत्। तथैव स्वनधातोः अपि लिटि लकारे एत्वाभ्यास लोप विकल्पेन रूपद्वैविध्यम्। अत्रापि सैव स्थितिः वर्तते। अकारः असंयुक्त हल मध्यस्थो नास्ति, तथापि फणादिगणे पाठ सामर्थ्यात् फणां च सप्तानाम् इति विधान सामर्थ्यात् एत्वाभ्यास लोपौ भवतः। लटि स्वनति लिटि एत्वाभ्यास लोप पक्षे सस्वान स्वेनतुः स्वेनुः स्वेनिथ स्वेनथुः स्वेन सस्वान सस्वन स्वेनिव स्वेनिम। एत्वाभ्यास लोपाभावे सस्वान सस्वनतुः सस्वनुः सस्वनिथ सस्वनथुः सस्वन सस्वान सस्वन सस्वनिव सस्वनिम। लुटि स्वनिता लृटि स्वनिष्यति लोटि स्वनतु लङि अस्वनात् विधिलिंगि स्वनेत् आशीर्लिंगि स्वन्यात्। लुङि अत्र रूपद्वयं भविष्यति। अयं धातुः न हकारान्तः न मकारान्तः न यकारान्तः नापि क्षणादिः। अतः अत्र हम्यन्तक्षण इति सूत्रं न प्रवर्तते। अतो हलादेर्लघोः इति अकारस्य वृद्धिर्विकल्पेन भवति। अतः रूपद्वयं भवति। लुङि अस्वनीत् अस्वानीत् लृङि अस्वनिष्यत्। अग्रे यः ध्वन धातुः वर्तते तस्य तु फणादित्वाभावात् फणादि सप्तान्तर्गतत्वाभावात् एत्वाभ्यास लोपौ नैव भवतः। अतः लिटि एकविधम् एव रूपम्। ध्वन धातोः रूपाणि लटि ध्वनति लिटि दध्वान दध्वनतुः दध्वनुः दध्वनिथ दध्वनथुः दध्वन दध्वान दध्वन दध्वनिव दध्वनिम। लुटि ध्वनिता लिटि ध्वनिष्यति लोटि ध्वनतु लङि अध्वनात् विधिलिंगि ध्वनेत् आशीर्लिंगि ध्वन्यात् लुङि अध्वनीत् अध्वानीत् लृङि अध्वनिष्यात्। कानिचन रूपाणि अत्र उक्तानि। स्यमु धातोः लिटि रूपद्वैविध्यं दर्शयितुं स्येमतुः सस्यमतुः
एकम रूपम एत्वाभ्यास लोप पक्षे, द्वितीयम एत्वाभ्यास लोपाभावे। अस्यमीत लुङि वृद्ध्यभावं दर्शयितुं। तथैव स्वनधातोः लिटि रूपद्वैविध्यं दर्शयितुं रूपद्वयम् उक्तं स्वेनतुः सस्वनतुः। लुङि वृद्धि विकल्पं दर्शयितुं एकैकं रूपम् उक्तम् अस्ति अस्वानीत वृद्धि पक्षे, अस्वनीत वृद्ध्यभाव पक्षे। अग्रे उक्तम् अस्ति विश्वणति अवश्वणति। स्वनति इत्यत्र वि इति उपसर्गयोगे अव इति उपसर्गयोगे च स्वनधातोः सकारस्य दन्तस्य मूर्धन्यादेशो भवति। सूत्रं स्मरन्तु। मूर्धन्यादेश विधायकं वेश्च स्वनो भोजने। शब्दम यह भुंक्ते भोजन काले सुरसुर इति शब्दं करोति। तत्र वेश्च स्वनो भोजने इति सूत्र व्याख्यान काले इमे उदाहरणे तत्र दत्ते अर्थः अपि तत्रैव निरूपितः। विश्वणति अर्थात सशब्दं भुंक्ते, एवमेव अवश्वणति अर्थात सशब्दं भुंक्ते। द्वयोः अपि पदयोः अर्थः समान एव। विश्वणति इत्यस्यापि अवश्वणति इत्यस्यापि द्वयोः अपि तिङन्त पदयोः अर्थो भवति सशब्दं भुंक्ते। भोजन काले शब्दः कश्चन भोजन प्रयुक्तो जायते। तत्र धातोः सकारस्य षत्वं भवति वेश्च स्वनो भोजने इति सूत्रेण लिखितम् अस्ति। वेश्च स्वनः इति षत्वम्। तदनन्तरं षकारात् परस्य अडादि व्यवहितस्य नकारस्य अट्कुफ्वाङ्नुं व्यवायते इति अणत्वमपि भवति। धातोः नकारस्य मध्ये वकारः अस्ति अट्, तदनन्तरम् अकारः अस्ति सोऽपि अट्, अड् द्वय व्यवधाने अणत्वं भवति। अतएव रूपं जायते विश्वणति अवश्वणति इति। फणादयो गताः। फणादयः सप्तधातवः फण धातुम् आरभ्य स्वन धातु पर्यन्तं संपूर्णाः संजाताः। अतः फणादिगण प्रयुक्तं यत् कार्यं हेत्वाभ्यास लोप रूपं तत् स्वन धातु पर्यन्तम् एव प्रवर्तते। ततः अग्रे ध्वन धातौ न प्रवर्तते इति सूचयितुं फणादयो गताः इत्युक्तम्। तदनन्तरम् एव ध्वन धातोः लिटि एकम् एव उदाहरणं दत्तं। हेत्वाभ्यास लोपाभावात् अत्र रूप द्वैविध्यं नास्ति। अस्माभिः उक्तमेव दध्वान दध्वनतु दध्वनु इत्यादि निरूपाणि भवतु। तो एते त्रयः धातवः उक्ताः। अग्रे धातुस्तः श्रम ष्टम अवैकल्ये विकलतायाः अभावे अवैकल्ये एतौ द्वौ धातु वर्तेते। द्वावपि शोपदेशौ स्तः। धात्वादेः शः सः मूर्धन्यस्य षकारस्य दन्त्यादेशो भवति। दन्त्यादेशे कृते ष्टम धातौ मूर्धन्यस्य निवृत्तौ तत्प्रयुक्तं ष्टुत्वम् अपि निवर्तते। अतः टकारस्य स्थाने तकारो भवति। पूर्वः समधातुः परः स्तमधातुः। अनयोः धातुओः रूपाणि समधातोः लटि समति, लिटि ससाम सेमतुः सेमुः। अत्र तु अतः एक हल मध्ये नादेशादेर लिटि इति सूत्रेण थलि च सेति इति सूत्रेण च एत्वाभ्यास लोपो भवतः। अत्र असंयुक्त हल मध्यस्थः अकारः वर्तते। ल्यणनिमित्तादेशादिकम् अपि न भवति। मूर्धन्यस्य षकारस्य यः सकारादेशः तत्र लिट् निमित्तं
न भवति। अतः तस्य असंयुक्त हल मध्यस्थस्य अकारस्य एत्वं भवति, अभ्यासलोपश्च भवति। अतः लिटि रूपाणि भवन्ति ससाम सेमतुः सेमुः, सेमिथ सेमथुः सेम, ससाम ससम, सेमिव सेमिम। अग्रे लुटि समिता, लिटि समिष्यति, लोटि समतु, लङि असमत, विधिलिंगी समेत, आशीर्लिंगी सम्यात। लुङि धातोः मान्तत्वात् हम्यन्तक्षण इति सूत्रेण वृद्धि निषेधे एकमेव रूपम् असमीत, लृङि असमिष्यत्। एवमेव स्तम धातोः स्तमति, तस्ताम तस्तमतुः तस्तमुः, अग्रे स्तमिता स्तमिष्यति, स्तमतु अस्तमत्, स्तमेत स्तम्यात्, अस्तमीत अस्तमिष्यत्। द्वयोः धातुओः लिटि एक एकं रूपम् उल्लिखितम् अत्र ग्रन्थे। ससाम समधातोः, तस्ताम स्तमधातुः। अग्रे धातुरस्ति ज्वलदीप्तौ। अस्य अनुवादः घटादिगणे आगतः अस्ति। घटादिगणे अस्यैव धातोः अनुवादः कृतः। दीप्त्यर्थकः ज्वलधातुः वर्तते। अस्य रूपाणि ज्वलति, जज्ज्वाल जज्ज्वलतु जज्ज्वलुः, ज्वलिता ज्वलिष्यति, ज्वलतु अज्वलत् ज्वलेत ज्वल्यात्। अग्रे अज्वालीत। अत्र नित्यं वृद्धि येन वृद्धि विकल्पं बाधित्वा नित्यं वृद्धि प्रवर्तते। सूत्रं किमस्ति? नित्यवृद्ध्यर्थम् अतोल रान्तस्य, अतः समीपौ यौ लरौ। अत्र अकार समीपवर्ती लकारः वर्तते, तदन्तस्य धातोः उपधायाः अकारस्य नित्यं वृद्धिर्भवति, तेन अज्वालीत इति एकं रूपं भवति। लृङि अज्वलिष्यत्। स्मारितं दयालुना आचार्येण अतोलरान्तस्य अज्वालीत। अग्रे चल कंपने। कंपने अर्थे गतौ अर्थे अस्माभिः प्रयुज्यते चल। चल चल हिंदी भाषायाम् अपि प्रयोगो भवति। अन्यास्वपि प्रांतीय भाषासु चल धातोः चलने अर्थे गतौ अर्थे प्रयोगो भवति। संस्कृत भाषायां तु अस्त्येव, नेपाली भाषायामपि भवेत्। चल चल इत्यर्थे चल इत्येव उच्यते। चलनु होस् नेपाली भाषायां कदाचित् उच्येत। मैथिली भाषायाम् उच्यते चलु चलु, संस्कृत भाषायां चल, हिंदी भाषायाम् अपि चल, चलिए एवं रूपेण प्रयोगो भवति। लटि चलति, लिटि चचाल चेलतु चेलुः एत्वाभ्यास लोपौ। लुटि चलिता, लिटि चलिष्यति, लोटि चलतु, चलतु चलता चलतां चलन्तु चल। हिंदी भाषायां यदुच्यते चल तत् संस्कृतमेव वर्तते। संस्कृते अस्ति चल, त्वं चल, चल चलतं चलत, चलानि चलाव चलाम। लङि अचलत्, विधिलिंगि चलेत, आशीर्लिंगि चल्यात्, लुङि अचालीत। अतोलरान्तस्य इति नित्यं वृद्धिः, लृङि अचालिष्यत्। चल कंपने। जल घातने, घातनम अत्र मारणम न अपितु घातनम तैक्ष्ण्यम, तीक्ष्णी भवनम, तीक्ष्णीकरणं वा। शस्त्राणि तीक्ष्णीक्रियन्ते, तत्र अर्थे जलधातोः प्रयोगः वर्तते। हिंदी भाषायां तु जलधातोः प्रयोगः
जलने दाहे अर्थे भवति, आग जलती है, लकड़ी जलती है, हाथ जलता है, दाहे अर्थे प्रयोगो भवति, प्रज्वलने अर्थे प्रयोगो भवति, संस्कृते तैक्ष्णीय अर्थे प्रयोगः अस्ति। संस्कृत भाषायाः व्यापकतायाः इदं प्रमाणम्। कश्चन धातुः कस्मिंश्चित् प्रदेशे एकस्मिन् अर्थे प्रयुज्यते, स एव धातुः अन्यस्मिन् देशे, न केवलं भारतस्य प्रदेशेषु अपितु अन्यस्मिन् देशे, पूर्व देशेषु वा उत्तर देशेषु वा दक्षिण देशेषु वा अन्यस्मिन् अर्थे प्रयुज्यते। एकस्यैव धातोः भिन्न भिन्न प्रत्ययान्तस्य प्रयोगः भिन्न भिन्न देशेषु भवति। अतः संस्कृत भाषा एक क्षेत्रस्य भाषा नास्ति, ब्रह्माण्डस्य भाषा वर्तते। संपूर्णे ब्रह्माण्डे अस्य प्रयोगो भवति। भवति, इदानीमपि भवति। स्वर्गे भवति न, देवाः कां भाषां जानन्ति? अत एव संस्कृते देवाः आराध्यन्ते, स्तुतयो गीयन्ते, मन्त्राः पठ्यन्ते, दुर्गा सप्तशत्यादयः धार्मिकग्रन्थाः पठ्यन्ते देवान् आराधयितुं, ते संस्कृतं जानन्ति। अतएव संस्कृत भाषा देवभाषा इत्युच्यते। देवाः स्वर्गे वसन्ति, स्वर्गस्य भाषा, अंतरिक्षस्य भाषा संस्कृतं। वैज्ञानिकाः वदन्ति, ये आधुनिकाः सन्ति ते किम् अस्मात् भूभागात् यः सन्देशः अंतरिक्षे प्रेष्यते, स सन्देशः यदि कस्याञ्चित् अन्यस्यां भाषायां प्रेष्यते, तस्य यम अर्थम उद्देश्य प्रेष्यते, तस्मात् अर्थात विपरीतः विकृतः अर्थः तत्र गत्वा जायते। परंतु संस्कृत भाषायां यह संदेशः अंतरिक्षस्थेषु वैज्ञानिकेषु तत्र स्थितेषु यानेषु यह संदेशः प्रेष्यते, सः संदेशः अविकल रूपेण तेनैव रूपेण तत्र तैः अंतरिक्षस्थैः जनैः प्राप्यते, तत्र विकारो न भवति। अन्यासु सर्वासु भाषासु अर्थ विकारो जायते, परंतु संस्कृत भाषायां कश्चन विकारो न जायते। यतो हि संस्कृते पदानां विन्यासे पौर्वापर्य भाव वैपरीत्ये अपि अर्थो न विपरिवर्तते, अर्थः स एव भवति। पदम कुत्रापि भवतु, यत् कर्तृतया प्रयुज्यते पदम तत् आदौ वा मध्ये वा अन्ते वा कुत्रापि भवतु, तत् पदम कर्तृवाचकम एव भवति। कर्मवाचकम पदम यत् प्रयुज्यते तत् कुत्रापि प्रयुज्यते चेत् कर्मैव वदति। क्रियावाचकम पदम कुत्रापि भवति, तत् पदम क्रियामेव वदति। अतः तत्र अर्थ विकारो न जायते। अस्य संपूर्णस्य लोकस्य भूलोकस्य भाषा तु वर्तते एव। महाभाष्ये पठितं शवतिर गतिकर्म कंबोजेषु एव भाषितो भवति। शवधातुः आगतः, शवधातुः कस्मिन् अर्थे आगतः? गतौ अर्थे। अत्र तु न प्रयुज्यते। अस्माकं देशे शवधातुः गतौ अर्थे न प्रयुज्यते, तर्हि कथम उक्तं शवगतौ? तो उक्तं कंबोजेषु भाषितो भवति। कंबोज देशान् गच्छन्तु, तत्र जनाः कंबोजवासिनः, कंबोडिया देशवासिनः गमनार्थे शवधातुं प्रयुञ्जते। शवतिर गतिकर्म कंबोजेष्वेव भाषितो भवति। विकारे एवैनम् आर्याः भाषन्ते। वयम् आर्याः स्मः, आर्यावर्तवासिनः। ते शवधातुं विकारे अर्थे प्रयुञ्जते।
निष्प्राणो यो देहः सः अस्माभिः शवः इत्युच्यते। शवयात्रा भवति श्मशानं प्रति, महाप्रस्थान यात्रा। तेन किं प्रमाणीक्रियते यत् संस्कृत भाषा सर्वदेश भाषा वर्तते, सर्वलोक भाषा वर्तते। अतएव भाष्यकृता उक्तम महान खलु शब्दस्य प्रयोग विषयः। कः महान प्रयोग विषयः? त्रयो लोकाः। संस्कृत शब्दस्य प्रयोग विषयः कः? त्रयो लोकाः। भूर्लोकः, भुवर्लोकः, स्वर्लोकश्च। उच्यते जल धातोः प्रयोग विषये उच्यते। जल धातोः रूपाणि जलति, लटि, लिटि, जजाल, जेलतुः, जेलुः, लुटि, जलिता, दृटि, जलिष्यति, लोटि, जलतु, लङि, अजलत, विधिलिङि, जलेत, आशीर्लिङि, जल्यात, लुङि, अजालीत, लृङि, अजालिष्यत, लृङि, अजलिष्यत। अग्रे शरणीयम्। अग्रे अस्ति टल धातु। टल धातु, अयं धातुः अटलं स्मारयति। अटलः आसीत् कश्चन नेता देशस्य, अटलो बिहारी, अटल बिहारी वाजपेयी प्रधानमंत्री बभूव। अस्माभिः गुरुचरणैः संपूर्ण भारतस्य वर्णन प्रसंगे तस्य अटल बिहारी वाजपेयी महोदयस्यापि स्मरणं कृतवन्तः। स्वपक्षतो न टलतीति हेतोः प्रसिद्धनामा अथवा किं पदमस्ति तत्र विख्यातनामा अटलो बिहारी। अटल तस्य अटलः इति यन्नाम तस्य नाम्नः अर्थः कः? यः स्वपक्षतः, स्वसिद्धान्ततः, स्ववचनतः न्याय मार्गात् यः कदाचित् न टलति, न टलति यः सः अटलः। अयमेव टल धातुः तत्र उच्यते। अटल सिद्धांत, अटल निर्णय, अटल निश्चय एवं उच्यते अस्माभिः। टल धातुः अस्ति। किंच अग्रे ट्वल धातुः अपि अस्ति वैक्लव्ये अर्थे, विक्लवी भवने। अनयोः धातुओः सहैव रूपाणि वक्तव्यानि। टलति, ट्वलति। टटाल टेलतुः टेलुः, ट्वलति टट्वलतुः टट्वलुः। असंयुक्त हल मध्यस्थत्वाभावात् ट्वल इत्यस्य न एत्वाभ्यास लोपो टल इत्यस्य भवति। टलिता ट्वलिता, टलिष्यति ट्वलिष्यति, टलतु ट्वलतु, अटलत अट्वलत, टलेत ट्वलेत, टल्यात ट्वल्यात, अटालीत अट्वालीत, अटलिष्यात् अट्वलिष्यात् भवतु। अत्रैव विरामः क्रियते। ओम शांति शांति शांति।